नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मोत्नाळ्। केन्द्रस्य भाजपा नेतृत्वस्य एनडीए सर्वकारः बोडो प्रादेशिक परिषद क्षेत्रस्य सर्वांगीण विकासाय कार्यं कुर्वन् अस्ति। तस्य द्रुत विकासाय 15 कोटिरूप्यकाणि स्वीकृतानि इति प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तम्। असम राज्यस्य कोकराझार मण्डले आभासीय माध्यमेन जनसभां सम्बोधयन् गुवाहाटी नगरे सः एतत् उक्तवान्। प्रधानमन्त्री अधोरेखितवान् यत् दशकान् यावत् हिंसायाः रक्तपातस्य च अनुभवः प्राप्तः बोडो प्रदेशः वृद्धेः स्थिरतायाः च नूतने युगे प्रविष्टवान्। सहस्रशः युवकाः मुख्यधारायां सम्मिलयितुं स्वशस्त्राणि समर्पितवन्तः इति। बोडोलैंड क्षेत्रस्य दीर्घकालिक उपेक्षायाः विषये कांग्रेस दलस्य निन्दां कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भाजपा नेतृत्वे एनडीए सर्वकारः अस्य क्षेत्रस्य सर्वांगीण विकासाय कार्यं कुर्वन् अस्ति। गुवाहाटी नगरे प्रधानमन्त्री 80,600 ऊनविंशतिसहस्र कोटिरूप्यकाणां विभिन्नानां विकास परियोजनानां भूमिपूजनम् उद्घाटनं राष्ट्राय समर्पणं च करिष्यति। यः सर्वकारः अवदत् यत् हिंद महासागर क्षेत्रे सर्वाणि विकासकार्याणि ये भारतस्य सुरक्षायाः आर्थिक हितेषु च प्रभावं कुर्वन्ति तेषां निरीक्षणं निकटतया प्रचलति। विदेशमन्त्री डॉक्टर एस जयशंकरः लोकसभायाम् एकस्य प्रश्नस्य प्रत्युत्तरे अवदत् यत् हिंद महासागरे भारतस्य हितानां रक्षणार्थं सर्वकारः समुचितान् उपायान् कुर्वन् अस्ति। सः अवदत् यत् हिंद महासागर प्रदेशेन सह अन्यैः देशैः सह भारतस्य सम्बन्धाः स्वयमेव स्वतन्त्रताः सन्ति। तृतीयेन देशेन सह सम्बन्धाः च भिन्नाः सन्ति। तालिबानस्य प्रवक्ता जबीहुल्लाह मुजाहिदः उक्तवान् यत् पाकिस्तान देशः काबुल कंधार पत्तिका इत्यादिषु अनेकेषु अफगान प्रान्तेषु नूतनानि सैन्य आक्रमणानि कृतानि यस्य परिणामेन महिलाः बालकान् च समेत्य नागरिकाणां क्षतिः अभवत्। रेल मंत्री अश्विनी वैष्णवः अवदत् यत् भारतीय रेल विभागेन प्रायः 77% यावत् समयबद्धतायाः लक्ष्यं प्राप्तम् अस्ति। एषु 24 क्षेत्रीय रेल विभागैः 90% समयपालनम् अभिलिखितम्। राज्यसभायां प्रश्नोत्तरकाले प्रत्युत्तरं प्रददन् श्री वैष्णवः अवदत् यत् नियत समयसीमायां रेलयानानाम् आगमनस्य प्रतिशतस्य आधारेण समयबद्धतायाः मापनं भवति। वस्त्रोद्योग मंत्री गिरिराज सिंहः अवदत् यत् वोकल फॉर लोकल आत्मनिर्भर भारत इत्येताभ्यां भावनाभ्यां देशस्य हस्ततन्तु क्षेत्रं सुदृढीकर्तुं तथा च एतद् देशस्य अद्वितीयस्य परिचयस्य प्रतिनिधित्वं करोति। भारतीय ऋतु विभागेन IMD इत्यनेन अद्य अरुणाचल प्रदेशे असम राज्ये मेघालये च प्रचंड वृष्टेः पूर्वानुमानं कृतमस्ति। छत्तीसगढ़ विदर्भ पंजाब उपहिमालयी पश्चिम बंग राज्यं सिक्किम उत्तराखंड इत्येतेषु प्रदेशेषु अपि मेघगर्जनेन विद्युद्योतनेन सह तीव्रवायोः ऋतु विभागेन पूर्वानुमानं प्रकटितम्। IMD इत्यनुसारम् अद्य मध्यप्रदेशे अरुणाचल प्रदेशे असम राज्ये मेघालये मराठवाडायां नागालैंड राज्ये मणिपुरे मिजोरम राज्ये त्रिपुरायां राजस्थाने चापि एतादृशी स्थितिः भविष्यति। अत्रान्तरे हिमाचल प्रदेशे कोंकणे गोवा राज्ये च उष्णतरंगस्य स्थितिः अपेक्षितम् अस्ति यत्र गुजरात प्रदेशे उष्ण आर्द्र ऋतोः स्थितिः प्रचलिष्यति। इति वार्ताः। धन्यवादाः।